श्री कृष्ण अथवा त्रैलोक्य विजयम नाम कवचम। नारद उवाच, भगवन् श्रोतुमिच्छामि किं मन्त्रं भगवान् हरः। कृपया दात परशु रामाय स्तोत्रं च वर्म च। को वास्य मन्त्रस्याराध्यः किं फलं कवचस्य च। स्तवनस्य फलं किं वा तद्भवान् वक्तुमर्हसि। नारायण उवाच, मन्त्राराध्यो हि भगवान् परिपूर्णतमः स्वयं। गोलोकनाथ श्रीकृष्णो गोप गोपीश्वरः प्रभुः। त्रैलोक्य विजयम् नाम कवचम् परमाद्भुतम्। स्तवराजम् महापुण्यम् भूतियोग समुद्भवम्। मन्त्रम् कल्पतरुम् नाम सर्वकाम फलप्रदम्। ददौ परशुरामाय रत्न पर्वत सन्निधौ। स्वयं प्रभा नदी तीरे पारिजात वनान्तरे। आश्रमे लोकदेवस्य माधवस्य च सन्निधौ। महादेव उवाच, वत्सा गच्छ महाभाग भृगुवंश समुद्भव। पुत्रादिकोऽसि प्रेम्णा मे कवच ग्रहणम् कुरु। श्रीणो राम प्रवक्ष्यामि ब्रह्माण्डे परमाद्भुतम्। त्रैलोक्य विजयम् नाम श्रीकृष्णस्य जयावहम्। श्रीकृष्णेन पुरा दत्तम् गोलोके राधिकाश्रमे। रासमण्डल मध्ये च मह्यम् वृन्दावने वने। अतिगुह्यतरम् तत्त्वम् सर्वमन्त्रौघ विग्रहम्। पुण्यात् पुण्यतरम् चैव परम् स्नेहाद् वदामि ते। यद्धृत्वा पठनात् देवे मूल प्रकृतिरीश्वरी। शुम्भम् निशुम्भम् महिषम् रक्तबीजम् जघानः। यद्धृत्वा हम् च जगताम् संघर्ता सर्वतत्त्ववेत्। अवध्यम् त्रिपुरम् पूर्वम् दुरन्तामपि लीलय। यद्धृत्वा पठनात् ब्रह्मा स सृजे सृष्टिमुत्तमाम्। यद्धृत्वा भगवान् शेषो विधत्ते विश्वमेव च। यद्धृत्वा कूर्मराजश्च शेषम् धत्ते हि लीलया। यद्धृत्वा भगवान् वायुः विश्वाधारो विभुः स्वयम्। यद्धृत्वा वरुणः सिद्धः कुबेरश्च धनेश्वराः। यद्धृत्वा पठनादिन्द्रो देवानामधिपः स्वयम्। यद्धृत्वा भाति भुवने तेजो राशिः स्वयम् रवेः। यद्धृत्वा पठनाच्चन्द्रो महाबल पराक्रमाः। अगस्ते सागरान् सप्त यद्धृत्वा पठनात् पपौ। चकार तेजसा जीर्णम् दैत्यम् वातापि संज्ञकम्। यद्धृत्वा पठनात् देवी सर्वाधारा वसुन्धरा। यद्धृत्वा पठनात् पूता गङ्गा भुवन पावनी। यद्धृत्वा जगताम् साक्षी धर्मो धर्मभृताम् वराः। सर्वविद्याधिदेवी सा यच्च धृत्वा सरस्वती। यद्धृत्वा जगताम् लक्ष्मीरन्नदात्री परात्परा। यद्धृत्वा पठनात् वेदान् सावित्री सा सुसावच। वेदाश्च धर्मवक्तारो यद्धृत्वा पठनात् भृगो। यद्धृत्वा पठनात् क्षुद्धस्तेजस्वी हव्यवाहनाः। सनत्कुमारो भगवान् यद्धृत्वा ज्ञानिनाम् वराः। दातव्यम् कृष्णभक्ताय साधवी च महात्मनि। षढाय परशिष्याय दत्त्वा मृत्युमवाप्नुयात्। त्रैलोक्ये विजयस्यास्य कवचस्य प्रजापतिः। ऋषिच्छन्दश्च गायत्री देवो रासीश्वरः स्वयम्। त्रैलोक्य विजये प्राप्तो विनियोगः प्रकीर्तिताः। परात्परम् च कवचम् त्रिषु लोकेषु दुर्लभम्। प्रणवो मे शिरः पातु श्रीकृष्णाय नमः सदा। पायात् कपालम् कृष्णाय स्वाहा पञ्चाक्षरः स्मृताः। कृष्णेति पातु नेत्रे च कृष्ण स्वाहेति तारकम्। हरये नमः इत्येवम् भ्रूलताम् पातु मे सदा। ॐ गोविन्दाय स्वाहेति नासिकाम् पातु सन्ततम्। गोपालाय नमो गण्डौ पातु मे सर्वतः सदा। ॐ नमो गोपाङ्गनेशाय कर्णौ पातु सदा मम। ॐ कृष्णाय नमः शश्वत् पातु मे धरयुग्मकम्। ॐ गोविन्दाय स्वाहेति दन्तौघम् मे सदावतु। पातु कृष्णाय दन्ताधो दन्तोर्ध्वम् क्लीं सदावतु। ॐ श्रीकृष्णाय स्वाहेति जिह्विकाम् पातु मे सदा। राशीश्वराय स्वाहेति तालुकम् पातु मे सदा। राधिकेशाय स्वाहेति कण्ठम् पातु सदा मम। नमो गोपाङ्गनेशाय वक्षः पातु सदा मम। ॐ गोपेशाय स्वाहेति स्कन्धम् पातु सदा मम। नमः किशोरवेशाय स्वाहा पृष्ठम् सदावतु। उदरम् पातु मे नित्यम् मुकुन्दाय नमः सदा। ॐ ह्रीं क्लीं कृष्णाय स्वाहेति करौ पातु सदा मम। ॐ विष्णवे नमो बाहु युग्मम् पातु सदा मम। ॐ ह्रीं भगवती स्वाहा नखम् पातु मे सदा।
ओम नमो नारायणायेति नखरंध्रं सदा वतु ओम रीं रीं पद्मनाभाय नाभिं पातु सदा मम ओम सर्वेशाय स्वाहेति कंकालं पातु मे सदा ओम गोपीरमणाय स्वाहा नितंबं पातु मे सदा ओम गोपीरमणनाथाय पादौ पातु सदा मम ओम रीं क्लीं ऋषिकेशाय स्वाहा सर्वं सदा वतु ओम केशवाय स्वाहेति मम केशान् सदा वतु नमः कृष्णाय स्वाहेति ब्रह्मरंध्रं सदा वतु ओम माधवाय स्वाहेति मेलोमानि सदा वतु ओम रीं श्रीं ऋषिकेशाय स्वाहा सर्वं सदा वतु परिपूर्णतमः कृष्णः प्राचां मां सर्वदा वतु स्वयं गोलोकनाथो मां आग्नेयां दिशि रक्षतु पूर्ण ब्रह्म स्वरूपस्य दक्षिणे मां सदा वतु नैऋत्यां पातु मां कृष्णः पश्चिमे पातु मां हरिः गोविन्दः पातु मां शश्वत् वायव्यां दिशि नित्यशः उत्तरी मां सदा पातु रसिकानां शिरोमणिः ऐशानां मां सदा पातु वृन्दावन विहारकृतो वृन्दावने प्राणनाथः पातु मामूर्ध्वदेशतः सदैव माधवः पातु बलिहारी महाबलः जले स्थले चान्तरिक्षे नृसिंहः पातु मां सदा स्वप्ने जागरणे शश्वत् पातु मां माधवः सदा सर्वान्तरात्मा निर्लिप्तः पातु मां सर्वतो विभुः इति ते कथितं वत्स सर्वमन्त्रौघ विग्रहं त्रैलोक्य विजयं नाम कवचं परमाद्भुतम् मया श्रुतं कृष्ण भक्त्रात् प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवत् कवचं धारयेत् यः कंठे वा दक्षिणे बाहवो सोऽपि विष्णुर्न संशयाः स च भक्तो वसेत् यत्र लक्ष्मीरवाणी वसेत् ततः यदि स्यात् सिद्ध कवचो जीवन मुक्तो भवेतु सः निश्चितं कोटि वर्षाणां पूजायाः फलमाप्नुयात् राजसूय सहस्राणि वाजपेय शतानि च अश्वमेधायुतानेव नरमेधायुतानि च महादानानि यानेव प्रादक्षिणं भवस्तथा त्रैलोक्य विजयस्यासे कलां नार्हन्ति षोडशीं व्रतोपवासनियमं स्वाध्यायाध्ययनं तपाः स्नानं च सर्वतीर्थेषु नाश्यार्हन्ति कलामपि सिद्धत्वं अमरत्वं च दासत्वं श्रीहरेरपि यदि स्यात् सिद्धकवचः सर्वं प्राप्नोति निश्चितम् सिद्धकवचो दशलक्षं जपेतु यः यो भवेत् सिद्धकवचः सर्वज्ञः स भवेत् ध्रुवम् इदं कवचमज्ञात्वा भजेत् कृष्णं सुमन्दधीः कोटिकल्पं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः गृहीत्वा कवचं वत्स महीम्निः क्षत्रियं कुरु त्रिशप्तकृतवो निःशङ्कः सदानन्दो हि लीलया राज्यं देयं शिरोदेयं प्रणादेयाश्च पुत्रक एवं भूतं च कवचं न देयं प्राणसङ्कटे इति श्रीकृष्ण अथवा त्रैलोक्य विजयं नाम कवचं सम्पूर्णम्।